स्वस्ति नो मिमिता अश्विना भगः स्वस्ति देव्य दितिरनर्वणः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथ्वी सुचेतु नः स्वस्ति नो मिमिता अश्विना भगः स्वस्ति देव्य दितिरनर्वणः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथ्वी सुचेतु नः स्वस्तये वायुमुपप्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा अवन्तु ऋभवः स्वस्तये स्वस्ति नो रुद्रः पात्वं हसः देवा अवन्तु ऋभवः स्वस्तये स्वस्ति नो रुद्रः पात्वं हसः स्वस्ति मित्रावरुण स्वस्ति पथ्यये रेवती स्वस्ति न इन्द्राश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति मित्रावरुण स्वस्ति पथ्यये रेवती स्वस्ति न इन्द्राश्चाग्निश्च स्वस्ति नो अदिते कृति स्वस्ति पन्थामनुचरेम सूर्याचन्द्रमसाविव स्वस्ति पन्थामनुचरेम सूर्याचन्द्रमसाविव पुनर्दद ताघ्नत जानत संगमे महि पुनर्दत ताघ्नत जानत संगमे महि संगमे महि संगमे महि शं न इन्द्राग्नि भवतामवोभिः शं न इन्द्रावरुणा रातहव्य शं न इन्द्राग्नि भवतामवोभिः शं न इन्द्रावरुणा रातहव्य शं इन्द्रा सोम सुविताय शं योः शं न इन्द्रा पूषणा वाजसातौ शं इन्द्रा सोम सुविताय शं योः
शं न इन्द्रा पूषणा वाजसातौ। शं नो भगः शमुनः शंसो अस्तु। शं नः पुरन्धिः शमुसन्तुरायः। शं नः सत्यस्य सुयमस्य शंसः। शं नो अर्यमा पुरुजातो अस्तु। शं नो भगः शमुनः शंसो अस्तु। शं नः पुरन्धिः शमुसन्तुरायः। शं नः सत्यस्य सुयमस्य शंसः। शं नो अर्यमा पुरुजातो अस्तु। शं नो धाता शमु धर्ता नो अस्तु। शं न उरुचि भवतु स्वधाभिः। शं नो धाता शमु धर्ता नो अस्तु। शं न उरुचि भवतु स्वधाभिः। शं रोदसी बृहती शं नो अद्रिः। शं नो देवानां सुहवानि सन्तु। शं रोदसी बृहती शं नो अद्रिः। शं नो देवानां सुहवानि सन्तु। शं नो अग्निर्ज्योतिर्निको अस्तु। शं नो मित्रा वरुणा अश्विना। शं नो अग्निर्ज्योतिर्निको अस्तु। शं नो मित्रा वरुणा अश्विना। शं नः सुकृतां सुकृतानिं सन्तु। शं न इशिरो अभिवातु वातः। शं नः सुकृतां सुकृतानिं सन्तु। शं न इशिरो अभिवातु वातः। शं नो द्यावा पृथ्वी पूर्वहुतौ। शं अन्तरिक्षं दृशयेनो अस्तु। शं नो द्यावा पृथ्वी पूर्वहुतौ। शं अन्तरिक्षं दृशयेनो अस्तु। शं न ओषधीर्वनिनो भवन्तु। शं नो रजसस्पतिरस्तु जिष्णुः। शं न ओषधीर्वनिनो भवन्तु। शं नो रजसस्पतिरस्तु जिष्णुः। शं न इन्द्रो वसुभिर्देवो अस्तु। शं आदित्येभिर्वरुणः सुशंसः। शं न इन्द्रो वसुभिर्देवो अस्तु। शं आदित्येभिर्वरुणः सुशंसः।
शं नो रुद्रो रुद्रेभिर्जलाशः शं नस्त्वष्टाग्नाभिरिह शृणोतु शं नो रुद्रो रुद्रेभिर्जलाशः शं नस्त्वष्टाग्नाभिरिह शृणोतु शं नः सोमो भवतु ब्रह्म शं नः शं नो ग्रावणाः शामुसन्तु यज्ञः शं नः सोमो भवतु ब्रह्म शं नः शं नो ग्रावणाः शामुसन्तु यज्ञः शं नः स्वरूणां मीतयो भवन्तु शं नः प्रसवः शं वस्तु वेदिः शं नः स्वरूणां मीतयो भवन्तु शं नः प्रसवः शं वस्तु वेदिः शं नः सूर्य उरुचक्षावुदेतु शं नश्चतस्रः प्रदिशो भवन्तु शं नः सूर्य उरुचक्षावुदेतु शं नश्चतस्रः प्रदिशो भवन्तु शं नः पर्वता ध्रुवयो भवन्तु शं नः सिन्धवः शामुसन्तु आपः शं नः पर्वता ध्रुवयो भवन्तु शं नः सिन्धवः शामुसन्तु आपः शं नो अदिति भवतु व्रतेभिः शं नो भवन्तु मरुतः स्वर्गाः शं नो अदिति भवतु व्रतेभिः शं नो भवन्तु मरुतः स्वर्गाः शं नो विष्णुः शमुपूषानो अस्तु शं नो विष्णुः शमुपूषानो अस्तु शं नो भवित्रं शं वस्तु वायुः शं नो देवः सविता त्रायमाणः शं नो भवन्तु उषसो विभाति शं नो देवः सविता त्रायमाणः शं नो भवन्तु उषसो विभाति शं नः पर्जन्यो भवतु प्रजाभ्यः शं नः क्षेत्रस्य पातिरस्तु शम्भुः शं नः पर्जन्यो भवतु प्रजाभ्यः शं नः क्षेत्रस्य पातिरस्तु शम्भुः
शं नो देवा विश्वदेवा भवन्तु शं सरस्वती सहधीभिरस्तु शं नो देवा विश्वदेवा भवन्तु शं सरस्वती सहधीभिरस्तु शं अभिषाचः शमुरातिशाचः शं अभिषाचः शमुरातिशाचः शं नो दिव्याः पार्थिवाः शं नो अप्याः शं नो दिव्याः पार्थिवाः शं नो अप्याः शं नः सत्यस्य पतयो भवन्तु शं नो अर्वन्तः शमुसन्तु गावः शं नः सत्यस्य पतयो भवन्तु शं नो अर्वन्तः शमुसन्तु गावः शं नः ऋभवः सुकृतः सुहस्ताः शं नो भवन्तु पितरो हवेषु शं नः ऋभवः सुकृतः सुहस्ताः शं नो भवन्तु पितरो हवेषु शं नो अज एकपादेवो अस्तु शं नो हिर्बुध्न्याः शं समुद्रः शं नो अज एकपादेवो अस्तु शं नो हिर्बुध्न्याः शं समुद्रः शं नो अपाम्नपात्पेरुरस्तु शं नः पृश्नीर्भवतु देवगोपाः शं नो अपाम्नपात्पेरुरस्तु शं नः पृश्नीर्भवतु देवगोपाः को वः स्तोमं राथतियं जुजोषथ विश्वे देवासो मनुषो यतिष्ठन् को वः स्तोमं राथतियं जुजोषथ विश्वे देवासो मनुषो यतिष्ठन् को वोध्वरं तु विजाता अरं करद्यो नः पर्षत् अत्यम् अह स्वस्तये को वोध्वरं तु विजाता अरं करद्यो नः पर्षत् अत्यम् अह स्वस्तये येभ्यो होत्रां प्रथमाम् आयेजे मनुः समिधाग्निर्मनसा सप्त होतृभिः येभ्यो होत्रां प्रथमाम् आयेजे मनुः समिधाग्निर्मनसा सप्त होतृभिः त आदित्या अभयं शर्म यच्छद् सुगानः कर्तुसुपथा स्वस्तये त आदित्या अभयं शर्म यच्छद् सुगानः कर्तुसुपथा स्वस्तये
य ईशिरे भुवनस्य प्रचेतसो विश्वस्य स्थातुर्जगतश्च मन्तवः य ईशिरे भुवनस्य प्रचेतसो विश्वस्य स्थातुर्जगतश्च मन्तवः तेन कृतादकृतादेन सस्पर्यध्यादेवासः विपृता स्वस्तये तेन कृतादकृतादेन सस्पर्यध्यादेवासः विपृता स्वस्तये भरेष्विन्द्रं सुहवं हवामहे अहोमुचं सुकृतं दैव्यं जनं भरेष्विन्द्रं सुहवं हवामहे अहोमुचं सुकृतं दैव्यं जनम् अग्निं मित्रं वरुणं सातये भगम् अग्निं मित्रं वरुणं सातये भगं ध्यावा पृथिवी मरुतः स्वस्तये ध्यावा पृथिवी मरुतः स्वस्तये सुत्रामाणं पृथिवीं ध्यामनेहसं सुशर्माणम् आदितिं सुप्रणीतिं सुत्रामाणं पृथिवीं ध्यामनेहसं सुशर्माणम् आदितिं सुप्रणीतिं देवीं नावं सवित्रामनागसं देवीं नावं सवित्रामनागसम् अस्रवन्तीमारुहे मा स्वस्तये अस्रवन्तीमारुहे मा स्वस्तये विश्वे यजत्रा अधिवोचतोतये त्रायध्वं नो दुरेवाय अभिहृतः विश्वे यजत्रा अधिवोचतोतये त्रायध्वं नो दुरेवाय अभिहृतः सत्याय वो देव हुत्याहुवेम सत्याय वो देव हुत्याहुवेम शृण्वतो देव अवसे स्वस्तये शृण्वतो देव अवसे स्वस्तये अपायिवाम् अपविश्वाम् अनाहुतिम् अपारातिं दुर्विदत्राम् अघायतः अपायिवाम् अपविश्वाम् अनाहुतिम् अपारातिं दुर्विदत्राम् अघायतः आरे देवाद्वेषो अस्मद्युयोतन उरुणः शर्मा यच्छदा स्वस्तये आरे देवाद्वेषो अस्मद्युयोतन उरुणः
नः शर्मा यच्छदा स्वस्तये अरिष्ठा समर्तो विश्वयेधते पप्रजाभिर्जायते धर्मणस्परि अरिष्ठा समर्तो विश्वयेधते प्रप्रजाभिर्जायते धर्मणस्परि यमादित्यासो नयथ सुनीतिभिः अति विश्वानि दुरितस्वस्तये यमादित्यासो नयथ सुनीतिभिः अति विश्वानि दुरितस्वस्तये देवासो वथवाजसातौ यं शूरसाता मरुतो हि दे धने यं देवासो वथवाजसातौ यं शूरसाता मरुतो हि ते धने प्रातर्यावाणं रथमिन्द्रसानसिं अरिष्यन्तमा रुहेम स्वस्तये प्रातर्यावाणं रथमिन्द्रसानसिं अरिष्यन्तमा रुहेम स्वस्तये स्वस्ति नः पथ्यासु धन्वसु स्वस्त्यप्सु वृजने स्वर्वती स्वस्ति नः पथ्यासु धन्वसु स्वस्त्यप्सु वृजने स्वर्वती स्वस्ति नः पुत्रकृतेषु योनिषु स्वस्तिराय मरुतो दधातन स्वस्ति नः पुत्रकृतेषु योनिषु स्वस्तिराय मरुतो दधातन स्वस्तिरिति प्रपथे श्रेष्ठारेक्ष्ण स्वस्त्यभीय वाममेति स्वस्तिरिति प्रपथे श्रेष्ठारेक्ष्ण स्वस्त्यभीय वाममेति सानो अमासो अरणे निपातु स्वावेश भवतु देवगोपा तानो अमासो अरणे निपातु स्वावेश भवतु देवगोपा वाप्लते ये सुनुरविवृधत् वो विश्व आदित्य अदिते मनीषी ये वाप्लते ये सुनुरविवृधत्
ऋतं च सत्यं चाभिधात् तपसोऽध्यजायत ततो रात्र्यजायत ततः समुद्रो अर्णवः ऋतं च सत्यं चाभिधात् तपसोऽध्यजायत ततो रात्र्यजायत ततः समुद्रो अर्णवः समुद्रात् अर्णवादति संवत्सरो अजायत अहोरात्राणि विदधत् विश्वस्य मिषतो वशी समुद्रात् अर्णवादति संवत्सरो अजायत अहोरात्राणि विदधत् विश्वस्य मिषतो वशी सूर्य चन्द्रमसौ धाता यथा पूर्वम् अकल्पयत् सूर्य चन्द्रमसौ धाता यथा पूर्वम् अकल्पयत् दिवं च पृथिवीं च अन्तरिक्षम् अथो स्वः दिवं च पृथिवीं च अन्तरिक्षम् अथो स्वः समिद्युवसे वृषन्नग्ने विश्वानि अर्या इळस्पदे समिध्यसे स नो वसून्याभर समिद्युवसे वृषन्नग्ने विश्वानि अर्या इळस्पदे समिध्यसे स नो वसून्याभर संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवाभागं यथा पूर्वे संजानान उपासते संगच्छध्वं संवदध्वं संवो मनांसि जानताम् देवाभागं यथा पूर्वे संजानान उपासते समानो मंत्रः समितिः समानि समानं मनः सह चित्तमेषाम् समानं मन्त्रम् अभिमन्त्रयेवः समानेन वो हविषा जुहोमि समानो मन्त्रः समितिः समानि समानं मनः सह चित्तमेषाम् समानं मन्त्रम् अभिमन्त्रयेवः समानेन वो हविषा जुहोमि समानीव आकूतिः समाना हृदयानि वः समानम् अस्तु वो मनो यथा वः सुसहसति